नमो नमः महोदय। नमस्कारं सर्वेषां। या कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभृतिभिः देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा शुक्लां ब्रह्मविचारसार आद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीमभयदाम् जाड्यान्धकारापहाम् हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरी भगवतीं बुद्धिप्रदां शारदाम् बुद्धिप्रदां शारदाम्। अस्तु, सादरं धन्यवादाः। अधुना मीना भगिनी समागता अस्ति। अहं निवेदयामि मीना भगिनी अस्य सत्रस्य सञ्चालनं करोतु। धन्यवादाः भ्राता। क्षम्यतां सर्वेषां कृते, यतोहि मम अन्तर्जालसमस्या आसीत्, ततः अहम् अन्म्यूट् कर्तुं न शक्तवती। भवान् वदन् आसीत् किन्तु न अभवत्। क्षम्यतां सर्वेषां कृते। अधुना सरस्वती वन्दना अनन्तरं वयं यथा अस्माकं परम्परा अपि अस्ति यत् वयं संस्थानं जानीमः, तथा किन्तु किं संस्थानं नाम किम् इति ज्ञातुं वयं संस्थान गाथां शृणुमः। अतः संस्थान गाथां गायति सुषमा अग्रवाल भगिनी। जी महोदय, नमो नमः, धन्यवादः। ध्वनि आगच्छति? आम्। जी महोदय, सर्वेभ्यो नमो नमः। संस्थान गीतिका। श्रुति सार भार विचार हारं ग्राहयत् प्रतिपलमलं निज संस्कृतिं जनमोहिनीं संवर्धयत् कविकुलकलम् ऋषिमुनि महापुरुषादिभूषित संस्कृतं जनयत् श्रुतं संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमाद्भुतम् वसुधादिकविकमनीय रचना सारकं गुणिमन्दिरम् भवभूति पञ्चम वेद भारत भाव भावन चन्दिरम् कवि कालिदास कलाकलापं दर्शयत् कवि संश्रितम् संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमाद्भुतम् प्राकृतकवित्वविकासकं मृदुपालिकव्यविभावकम् पुरुषार्थपथ संसर्जकं प्रादेशिकं गुरुदर्शकम् भाषा प्रसारण धर्मलीनं लौकिकं बुध भावितं संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमाद्भुतम्
योग प्रयोग पुरोहितादि सुराष्ट्रवैभव रक्षकम् निद्रानिमीलित चक्षुषां धृतमेव नेत्र विमोचकम् साहित्य दर्शन मूल भित्ति नवीन कवि गुण शोधकम् संस्थान में तज्जयतु भुवि उत्तर प्रदेशजमद्भुतम् संस्थान में तज्जयतु भुवि उत्तर प्रदेशजमद्भुतम्। धन्यवाद। जयतु संस्कृतं जयतु भारतम्। धन्यवादाः भगिनी। संस्थानमेतज्जयतु। धन्यवादाः। अस्मिन् क्रमे अहम् अर्पिता भगिनी आह्वयामि। पञ्चजनम् आचरन्ति। अर्पिता भगिनी। सर्वेभ्यः नमो नमः। अद्यतनं पञ्चाङ्गं युगाब्दः 5127तमः संवत्सरः 2022तमः अयनं दक्षिणायनं ऋतुः वर्षा मासः भाद्रपदः पक्षः कृष्णः तिथि दशमी नक्षत्रं मृगशिरा वासरः सोमवासरः चन्द्रवासरः दिनाङ्कः 2025तमवर्षस्य अगस्त मासस्य 18तमः दिनाङ्कः। सर्वेभ्यः शुभं भूयात्। धन्यवादः। धन्यवादाः भगिन्यै, बहुशः धन्यवादाः। इदानीं वयम् अग्रे सरामः। अतिथिदेवो भव इति अस्माकं भारतीयाः परम्परा वर्तते। अतः समागतानां परिचयं कारयितुम् अहम् उत्तरप्रदेश संस्कृतसंस्थानस्य प्रशिक्षिका अनीता वर्मा भगिनीं निवेदयामि। भगिनी आगच्छन्तु, समागतानां परिचयम् आचरन्तु इति। अनीता भगिनी। ध्वनि आयाति? आं भगिनि। हरि ओम्। नमः सभायै। यमं माता पितरो क्लेशं सहेते सम्भवे नृणां न तस्य कृतिः शक्या कर्तुं वर्षशतैरपि। उत्तरप्रदेश संस्कृत संस्थानस्य सञ्चालितस्य संस्कृतभाषा शिक्षण आयोजनस्य प्रेरणासत्रे अस्मिन् उपस्थितानां संस्कृत अनुरागिणां प्रशिक्षिका ऑनलाइन शिक्षण परिचयं साम्प्रतं डॉक्टर निशा महोदयाम् उपस्थित अस्मान् वर्गति। पंचविंशतिवर्षेभ्यः संस्कृतस्य सेवां कुर्वती अस्ति। संस्कृतभारत्याः नैकानां दायित्वानां पश्यन्ती अस्ति। सम्प्रति इयं महोदया इलाहाबाद केन्द्रीय विश्वविद्यालय संघटक कन्या महाविद्यालये संस्कृत पदं कुर्वाणा वर्तते। अहम् आसाहे महोदयानाम् उद्बोधनं दर्शनं च निश्चयेन अस्मान् वदिष्यति इति नास्ति कश्चित् संस्कृत संस्थानस्य निदेशक किमतां विनयः योजना प्रभात श्री भगवान चौहान प्रशिक्षण प्रमुख
श्री सुधीष्ट कुमार मिश्र उत्तर प्रदेश संस्कृत संस्थानस्य निदेशक श्रीमतां विनय श्रीवास्तव महोदयानां योजना प्रभारी श्रीमतां श्री भगवान सिंह चौहान प्रशिक्षण प्रमुखः श्री सुधीष्ट कुमार मिश्र वर्याणां समन्वयकाः श्री धीरज मेथाणी दिव्यरंजन महोदयानां श्री राधा शर्मा महोदयानां च हार्दं स्वागतम् अभिनन्दनं च व्याहरामि। सत्र संचालने सहयोगं कुर्वन्तः महेंद्र मिश्र, मीना कुमारी, विष्णु पाठक, दीपमाला इत्येतेषामपि स्वागतं करोम्यहम्। अन्ते अस्याः संस्कृत वाग्व्यवहार कक्षायाः शिक्षार्थिनाम् अपि हार्दं स्वागतम् अभिनन्दनं च करोमि। धन्यवादः। धन्यवादाः भगिन्यैः, बहुशः धन्यवादाः। अन्तर्जालसमस्याकारणेन वयं बहु सम्यक्तया न श्रुतवन्तः पूर्णम्। अस्तु, अग्रे सरामः। न भगिनी जी धन्यवाद। प्रणतिभावै व्याहरामः। स्वागतं, शुभवन्दनं। समागतानां वाचिकं स्वागतं कर्तुम् अस्माकं समन्वयिका सुश्री राधा शर्मा महोदया सम्प्रार्थयन्ते यत् आगतानां वाचिकं स्वागतं कृत्वा संस्थानस्य सूक्ष्मरूपेण प्रास्ताविकम् अस्माकं सम्मुखे प्रस्तौतु इति राधा शर्मा महोदय। अयं निजः परो वेति गणना लघुचेतसाम् उदारचरितानान्तु वसुदैव कुटुम्बकम्। संचालक महोदयायै कोटिशः धन्यवादः। सर्वत्र अन्तर्जाल समस्या वर्तते, तस्मात् अहं वीडियो न उद्घाटितवती। अत्रापि वृष्टिकारणात् अन्तर्जाल समस्या विद्यते। भवत्यै पुनः कोटिशः धन्यवाद यत् मह्यं स्वागतस्य अवसरः प्रदत्तः। प्रणतिभावैः व्याहरामः। स्वागतं, शुभवन्दनम्। उत्तर प्रदेश संस्कृत संस्थानेन ऑनलाइन प्रशिक्षण पाठ्यक्रम निर्माण योजनायाः अंगत्वेन संचालितानां सद्यस्थ प्रथम द्वितीय स्तर भाषा शिक्षण कक्षया माध्यमेन प्रेरणासत्रं समाचर्यते। कार्यक्रमे अस्मिन् भवतां हार्दं स्वागतम् अभिनन्दनं च वच्मि। उत्तर प्रदेश संस्कृत संस्थानम् अनया योजनया सह अन्याः योजनाः यथा योग, पौरोहित्य, ज्योतिष एवं च गृहे गृहे योजना इत्यादि योजनाः उत्कृष्टतया संचरन्ति। अद्य अस्माकं परं सौभाग्यं वर्तते यत् अस्मिन् कार्यक्रमे संस्कृत विदुषी डॉक्टर शिखा खन्ना वर्याः अस्मान् प्रेरयितुं बोधितुं च अस्माकं मध्ये ऑनलाइन माध्यमेन समागताः विद्यन्ते। इमा महाभागाः आर्यकन्या डिग्री कॉलेज प्रयागराजे संस्कृत विभागे सहायक प्राध्यापकस्य पदम् अलङ्कुर्वन्ति। इदं प्रेरणासत्रं स्वतन्त्रता आन्दोलने संस्कृतस्य संस्कृत विदुषाणां च योगदानम् इति विषयम् आधृत्य वर्तते। सत्रेऽस्मिन् डॉक्टर निशावर्याणां वाक्पुष्पैः हार्दं स्वागतम् अभिनन्दनं च करोमि। सत्रस्यास्य प्रेरणादायकानां कार्यकारी अध्यक्षाणां IAS आलोक कुमार वर्याणां अस्मत् संरक्षकानां मान्य निदेशकानां विनय श्रीवास्तव वर्याणां प्रधान सहायकाः येषां नेतृत्वे इयं योजना संचाल्यमाना वर्तते श्रीमन्तः श्री भगवान सिंह चौहान वर्याणां च हार्दं स्वागतम् अभिनन्दनं च वच्मि। योजनागणे प्रशिक्षण प्रमुखानां प्रशिक्षण समन्वयकानां च हार्दं स्वागतम् अभिनन्दनं च करोमि। सत्र संचालकेषु दीपमाला, मीना कुमारी, अनीता वर्मा, महेंद्र मिश्र, विष्णु कुमार पाठकश्च एतेषां प्रशिक्षक बान्धवानाम् अपि स्वागतम् वच्मि। कार्यक्रमे मंगलाचरणम् अन्येषु कार्यक्रमेषु भागगृहीतॄणां
उपस्थितानां च शिक्षार्थिनाम् अन्येषां सामाजिकानां च अभिनन्दनं करोमि। यथा कार्यक्रमस्य विषयः अस्ति संस्कृत विदुषाणां च योगदानं स्वतन्त्रता आन्दोलने। आचार्याः पण्डिताश्चापि काव्यगीत प्रबन्धकैः जागृतां चेतनां कृत्वा राष्ट्रे दत्तवन्तः बलम्। अनेके आचार्याः पण्डिताः काव्यकाराश्च यथा काशीनाथ त्रिवेदीवर्याः, विष्णुभट्टशास्त्रीवर्याः, माधवरावशास्त्रीवर्याः इत्यादयः संस्कृतभाषायां कविताः, गीतानि, निबन्धान् च रचयित्वा जनमानस कल्याणाय स्वतन्त्रता चेतनां जागृतवन्तः। एवं च गुरुकुलेषु विद्यालयेषु अपि संस्कृत पाठैः विद्यार्थिनां हृदये राष्ट्रप्रेमं बलिदान भावनां च जागृतवन्तः। एतेन सार्धमेव पुनः तावत् भवतां सर्वेषां नमो नमः महोदय। महामहनीयमेधाविन् त्वदीयं स्वागतं कुर्मः। गुरोगीर्वाणभाषायां त्वदीयं स्वागतं कुर्मः। दिनं नो धन्यतं मेतत् इयं मङ्गलमयी वेला। दिनं नो धन्यतं मेतत् इयं मङ्गलमयी वेला। वयं यद्बालकायते त्वदीयं स्वागतं कुर्मः। वयं यद्बालकायते त्वदीयं स्वागतं कुर्मः। महामहनीयमेधाविन् त्वदीयं स्वागतं कुर्मः। न काचित् भावना भक्तिः, न काचित् साधना शक्तिः। न काचित् भावना भक्तिः, न काचित् साधना शक्तिः। परं श्रद्धा सुमाञ्जलिभिः त्वदीयं स्वागतं कुर्मः। परं श्रद्धा सुमाञ्जलिभिः त्वदीयं स्वागतं कुर्मः। महामहनीयमेधाविन् त्वदीयं स्वागतं कुर्मः। किमधिकं ब्रूमहे श्रीमन् निवेदनमेतदेवैकम्। किमधिकं ब्रूमहे श्रीमन् निवेदनमेतदेवैकम्। न बालाविस्मृतिं नेयाः त्वदीयं स्वागतं कुर्मः। न बालाविस्मृतिं नेयाः त्वदीयं स्वागतं कुर्मः। महामहनीयमेधाविन् त्वदीयं स्वागतं कुर्मः। न धूपं दीपनैवेद्यं न किञ्चित् भक्तिसाहित्यं। न धूपं दीपनैवेद्यं न किञ्चित् भक्तिसाहित्यं। न पुष्पं चन्दनं श्रीमन् त्वदीयं स्वागतं कुर्मः। न पुष्पं चन्दनं श्रीमन् त्वदीयं स्वागतं कुर्मः। महामहनीयमेधाविन् त्वदीयं स्वागतं कुर्मः।
गुरो गीर्वाणभाषायां त्वदीयं स्वागतं कुर्मः त्वदीयं स्वागतं कुर्मः त्वदीयं स्वागतं कुर्मः। धन्यवाद। नमो नमः। धन्यवादाः भगिन्यैः। सुमधुरं स्वागतगीतं गीतवत्यै भगिन्यै साधुवादाः धन्यवादाः च। पाठयेम संस्कृतं जगति सर्वमानवान् प्रापयेम भारतं सपदि परमवैभवम्। अस्मिन् क्रमे अहं कुमार शिवानंद महोदयं सादरं प्रार्थयामि। महोदय आगत्य सुभाषितं प्रस्तौतु इति। कुमार शिवानंद महोदयाः। नमो नमः महोदय। मम नाम कुमार शिवानंद। अहम श्लोकं पठामि। धन धान्य प्रयोगेषु विद्या संग्रहेषु च आहारे व्यवहारे च त्यक्त्य लज्जः सुखी भवेत्। भावार्थ, धन धान्य व्यवहारेषु विद्या लाभ काले भोजन काले परस्पर व्यवहारे च या लज्जां न करोति स एव सुखी भवति। धन्यवादः। बहु शोभनं महोदय, धन्यवादाः। ग्रामे ग्रामे नगरे नगरे विलसतु संस्कृतवाणी सदने सदने जन जन वदने जयतु चिरं कल्याणी जयतु चिरं कल्याणी। अस्मिन् क्रमे यथा अस्माकं यदा कक्षाः भवन्ति तत्र ये प्रतिभागिनः भवन्ति तेषामपि कश्चित् अनुभवः स्यात्, ते अपि किमपि वक्तुं कामः स्युः। अतः तेषु अहं प्रिया श्रीवास्तव भगिनीम् आह्वयामि, आगच्छन्तु स्वस्य अनुभवम् अत्र प्रस्तौतु। प्रिया भगिनी। धन्यवादः महोदय। नमो नमः सर्वेभ्यः। युगे युगे स्वतन्त्रता संग्रामे अपि जननीभ्यः कियत् योगदानः अस्ति वयं न जानीमः। अहं ज्ञातुमपि न शक्नोमि। अहं जननीभ्यः कृते हार्दिकः आभारः निवेदयामि। भवतां धन्यवादः अस्ति यत् भवन्तः माम् अनुभवकथनं वक्तुम् अवसरः प्रददति। मम नाम प्रिया श्रीवास्तवः अस्ति। अहं गृहिणी अस्मि। अहं बेङ्गलूरुनगरे निवसामि। अहम् उत्तमा माता कथं भविष्यति इति चिन्तयामि। बेङ्गलूरुनगरे अहं बहु भाषां वक्तुं शक्नुवन्तः जनाः मुख्यतः मातरः दृष्टवती। ते तव मातृभाषाम् उदाहरणार्थं कन्नडः, तेलुगुः, तमिळः, उडिया इत्यादि तव बालकान् बालिकाः च वदन्ति इति अहं श्रुतवती। मम मातृभाषा हिन्दी अस्ति। हिन्दी संस्कृतभाषायाः दुहिता अस्ति, अतः अहं संस्कृतभाषामपि ज्ञातुम् इच्छामि। तथापि प्राचीनपरम्परायाः अनुसारेण आरम्भे बालकान् बालिकाः शब्दानां धातुरूपाणां च अभ्यासः संस्कृतशिक्षणस्य एकः सुगमविधिः आसीत्। अहं संस्थानस्य आभारी अस्मि यत् ते संस्कृते पदानां वयं सम्यक् रूपेण पाठन्ति अस्मभ्यं कृते संस्कृतभाषां शिक्षणं प्रददति। अहं भूतपूर्वे केन्द्रीय संस्कृत विश्वविद्यालयस्य नाट्यशास्त्र अनुसंधान केन्द्रे षाण्मासिक प्रमाणपत्रं पाठ्यक्रमे नामाङ्कनं कृतवती। ते 5 आचार्यगणाः वयं संस्कृतस्य काव्यानि, नाट्यशास्त्रस्य विद्यां, संगीत व चतुर्वाद्यस्य ज्ञानं रसमयरूपेण वयं पाठितवन्तः। वयं महाकविभासस्य मध्यमव्यायोगः, महाकविभूतिकृतस्य उत्तररामचरितं, मालतीमाधवं, ताण्डुलप्रस्थीयं, हास्यनाटक भगवदज्जुक्यं, महाकविकालिदासस्य अभिज्ञानशाकुन्तलं पठितवन्तः। तदा अहं ज्ञातवती यत् संस्कृतस्य काव्येषु भावः अति उत्तमः अस्ति। कालपर्यन्तम् अहम् अन्य इतिहासग्रन्थस्य व पुस्तकस्य अध्ययनम् अपि कृतवती। चरित्रनिर्माणार्थं, सम्यक् चिन्तनार्थं, सम्यक् वार्तालापार्थं
संस्कृतभाषायां ज्ञानम् उपयोगः अस्ति इति अहं मन्ये। अतः मम सौभाग्यः अस्ति यत् अहं स्वधर्मपालनार्थं संस्कृतस्य छात्रा अस्मि। जयतु संस्कृतं, जयतु भारतम्। पुनः अन्तर्जालीय समस्या समागता अस्ति, तन्निमित्तं संस्कृतभाषा नैवा क्लिष्टा न च कठिना। श्रूयते खलु? ओम श्रूयते श्रूयते, वदतु। इदानीं सुरस सुबोधा विश्वमनोज्ञा ललिता हृदया रमणीया अमृतवाणी संस्कृतभाषा नैवा क्लिष्टा न च कठिना इति भगिन्याः अनुभवा इति पंक्तिं सार्थं करोति। इदानीम् अस्मिन् क्रमे वयम् अग्रे गच्छामः। इदानीं पुनः सुभाषितं प्रस्तोतुम् आगच्छति सपना भगिनी। अहं निवेदयामि, आगच्छन्तु, सुभाषितं प्रस्तौतु इति सपना भगिनी। नमो नमः सर्वेभ्यः। नरत्वं दुर्लभं लोके विद्या तत्र सुदुर्लभा शीलं च दुर्लभं तत्र विनस्तत्र सुदुर्लभा। भावार्थ मनुष्यस्य जीवन दुर्लभमस्ति इह लोके विद्या तत्र दुर्लभः विद्यात् शीलं दुर्लभः विनयः अतीव दुर्लभम् अस्ति। धन्यवाद। धन्यवादाः भगिन्याः, बहुशः धन्यवादाः। इदानीं कालः अस्ति, अतः तदर्थमेव अहं रञ्जु भगिनीम् आह्वयामि। भगिनी तस्य अनुभवं प्रस्तौतु इति। रञ्जु भगिनी। सर्वे नमो नमः महोदय। मम नाम रञ्जु अस्ति। अहम् अनिता महोदया छात्रा अस्ति संस्कृत भाषा। संस्कृतभाषा अस्माकं भारतदेशस्य प्राचीनतम भाषा अस्ति। संस्कृतभाषा सर्वभाषाणां जननी अस्ति। संस्कृतभाषा देवभाषा अस्ति इति मन्यते। संस्कृतभाषायाः कारणात् बुद्धिः, विचारः च संस्कारः सर्वः भवन्ति। संस्कृतभाषा भारतीयसंस्कृतेः प्रतीकम् अस्ति। one निमेष। प्राचीन काले संस्कृत भाषा महत्वम्। प्राचीन काले सर्वे एव भारतीया संस्कृत भाषाया एव व्यवहारं कुर्वन्ति स्मः। कालान्तरे विविधाः प्रान्तीयाः भाषाः प्रचलिताः अभवन्, किन्तु संस्कृतस्य महत्त्वम् अद्यापि अक्षुण्णं वर्तते। सर्वे प्राचीनग्रन्थाः चत्वारो वेदाश्च संस्कृतभाषायाम् एव सन्ति। संस्कृतभाषा भारतराष्ट्रस्य एकतायाः आधारः अस्ति। संस्कृतभाषायाः यत् स्वरूपम् अद्य प्राप्यते तदेव अद्यतः सहस्रवर्षपूर्वम् अपि आसीत्। संस्कृतभाषायाः स्वरूपं पूर्वरूपेण वैज्ञानिक अस्ति। अस्य व्याकरणं पूर्णतः तर्कसम्मतः सुनिश्चितं च अस्ति। अधुनापि संस्कृत भाषा एव भारतस्य प्राणभूता भाषा अस्ति। राष्ट्रस्य ऐक्यं च साधयति। भारतीय गौरवस्य रक्षणाय एतस्याः प्रसारः सर्वैः एव कर्तव्यः। अतएव उच्यते संस्कृताश्रिताः। संस्कृत विद्वानानां योगदानस्य महत्त्वं। संस्कृते ज्ञानस्य च संरक्षणम्। भारतीय संस्कृते ज्ञानस्य च संरक्षणे संस्कृत विद्वांसः महत्वपूर्णां भूमिकां निर्वहन्ति। स्वतन्त्रता आन्दोलने योगदानम्।
संस्कृत विद्वांसः स्वतन्त्र आन्दोलने सक्रिय भूमिका निर्वहन्ति स्म। देशस्य स्वातन्त्र्ये च योगदानं ददति स्म। शिक्षा जागरूकता च संस्कृत विद्वांसः शिक्षायाः जागरूकतायाः च माध्यमेन स्वतन्त्रस्य महत्त्वं जनान् कथयन्ति स्म। भारतीय स्वतन्त्रता आन्दोलने संस्कृत विद्वानानां योगदानं महत्वपूर्णं जातम्। एषां प्रयत्नाः सदा स्मर्यन्ते। धन्यवादः महोदय। जयतु संस्कृतं, जयतु भारतम्। नमो नमः। वदतु। अहं सुभाषितं वदामि। अस्तु न भाषिको न संस्कारः सिंहस्य क्रियते वने विक्रमार्जितस्तस्य स्वयमेव मृगेन्द्रता। क्षमा करना, मुझे संस्कृत में बोलने उसका अर्थ बोलने के लिए नहीं आएगा। मगर हिंदी में मैं बोल सकता हूँ। आं वदतु महोदय, चिन्तां न करोतु, वदतु। तो इसका अर्थ ये है कि वन में जो सिंह है उनके लिए कोई ये बोलने की जरूरत नहीं है कि ये सिंह है, ये राजा है। उनका जो कर्म है और जिस तरह से वो पेश आते हैं उसी से ये समझ में आता है कि वो वन के राजा है। उसी तरीके से जो ऊंचे जगह पे जो लीडर है उनको ये कहने की कोई जरूरत नहीं है कि उनका कोई संस्कार हो या कुछ उनका जो सच में जो लीडर है उनको सब लोग पहचान जाते हैं कि ये लीडर है हमारे। धन्यवाद। हर्षदा भगिनी। धन्यवादाः महोदय, बहु सुन्दरम्। इदानीं हर्षदा भगिनी आगच्छन्तु, स्वप्रस्तुतिं प्रस्तौतु। आम्, नमो नमः। हरि ओम्। सर्वेभ्यः नमो नमः। अभिवादनञ्च। अहं सौहर्षदा हेमन्त, गृहिणी अस्मि। महाराष्ट्रराज्ये खान्देश प्रान्ते जलगांव नगरे निवसामि। सद्य अहं सन्थावर्गं चालयामि। अस्तु, वयं सर्वे अत्र संस्कृतसम्भाषणस्य कक्षायाः कृते एकत्रिताः सन्ति। बहु दीर्घकालतः मम मनसि इच्छा आसीत् अहं संस्कृतभाषा सम्यक् रूपेण वक्तुम् इच्छामि, पठामि, जानामि च, परन्तु अवसर समयश्च अभवत्। अभावेन एतद् न सम्भवत् स्म। किन्तु अद्य अहम् उत्तरप्रदेश संस्कृत संस्थान प्रति धन्यवादः वितनोमि। वयम् एतद् अवसरं दत्वा उपकृत्य कृतवान्। एतत् कक्षायाः अहम् आनन्दम् अनुभवामि, नूतनं च पठामि। यत् पूर्वम् अहं केवलं स्तोत्ररूपेण, गायनरूपेण संस्कृतं जानामि, किन्तु व्याकरणं भाषारूपेण न जानामि। परन्तु अधुना एतत् कक्षा कृत्वा अहं शनैः लघु लघु वाक्यानि निर्माणं कर्तुं शक्नोमि। सम्भाषणस्य लेखनस्य प्रयासम् अपि कर्तुं शक्नोमि। अत्र सर्वे प्रशिक्षकाः च सहकार्यं मार्गदर्शनं च कुर्वन्ति, पाठयति च। यदा कदा कोऽपि वार्ता मस्तिष्के न आगता तर्हि बहु संयमेन ते बोधयन्ति।
एतत् कक्षा अवसरं प्राप्त्वा अहं स्वस्य कृते कृतकृत्या अनुभूयते। एतत् कक्षायां बहवः नूतनानि अहं ज्ञातुं शक्नोमि, किन्तु अत्र अहं मम वक्तव्यं विरमामि। धन्यवादः। जयतु संस्कृतम्, आचरयतु संस्कृतं, वदतु संस्कृतं, जयतु भारतम्। धन्यवादः महोदय। धन्यवादाः भगिन्यै, बहुशः अधुना सः समयः आगतः यस्य प्रतीक्षा वयम् औत्सुकेन कुर्वन्तः स्मः। अहं नाधिकं विलम्ब्य संस्कृतस्य परं विदुषी अस्मन्मध्ये समागताः सन्ति। अद्य अस्माकं परं सौभाग्यं वर्तते यत् संस्कृतस्य परं विदुषी महोदयाः अस्मन्मध्ये सन्ति। एताः महाभागाः प्रयागराजे स्थिते आर्यकन्या स्नातकोत्तर महाविद्यालये सहायिकाचार्य पदम् अलङ्कुर्वाणाः सन्ति। पुनश्च संस्कृत प्रचार प्रसाराय निरन्तरं महोदया कुर्वती सर्वापि प्रेरयन् भवति। पुनश्च महोदया अहर्निशम् अस्मिन् सत्रे कुर्मः। अभी प्रेरयन्तु च महोदयाः। ध्वनिः श्रूयते? आमां भगिनी श्रूयते। सर्वप्रथमः अहम् अस्य कार्यक्रमस्य आयोजकः उत्तरप्रदेश संस्कृत संस्थानस्य तस्य निदेशकान् प्रति आभारं प्रकटयामि। एवम् अस्मिन् कार्यक्रमे अहम् अस्य कार्यक्रमस्य शिक्षकान् च प्रति अपि आभारं ज्ञापयामि यत् माम् अस्मिन् कार्यक्रमे योजितवन्तः। अद्य व्याख्यानस्य विषयः अस्ति स्वतन्त्रता आन्दोलने संस्कृतस्य संस्कृतविदुषां च योगदानम्। अहं स्वव्याख्यानमाध्यमेन किञ्चित् चर्चां करिष्यामि। आशा अस्ति कि सर्वे लाभं ग्रहीष्यन्ति। तो अहम् अधिकं समयं न स्वीकृत्य स्वविषयम् उपरि एव आगच्छामि। तो स्वतन्त्रता आन्दोलने संस्कृत विद्वानानां योगदानं महत्वपूर्णं जातम्। स्वातन्त्र्य आन्दोलने संस्कृत विद्वांसः स्वभूमिका निर्वहन्ति, यस्मिन् तेषां ज्ञानकौशल प्रयोगेन देशस्य स्वातन्त्र्ये योगदानं कृतम्। संस्कृत विद्वानानां योगदानस्य केचन उदाहरणानि अहं दास्यामि। प्रथमं स्वामी दयानंद सरस्वती। स्वामी दयानंद सरस्वती महान संस्कृत विद्वान समाज सुधारकश्च आसीत्। सः आर्य समाजस्य स्थापनं कृत्वा स्वातन्त्र्य आन्दोलने सक्रिय भूमिका निर्वहति स्म। द्वितीयः बालगंगाधर तिलकः। बालगंगाधर तिलकः महान स्वतन्त्रता सेनानी संस्कृत विद्वान् च आसीत्। तेन गीता रहस्य इति पुस्तकं लिखितम्, यस्मिन् सः भगवद्गीतायाः सिद्धान्तान् व्याख्यातवान्। तृतीयः औरबिन्दो घोषः। औरबिन्दो घोषः महान संस्कृत विद्वान् दार्शनिकः च आसीत्। सः वेदोपनिषद विषये अनेकानि पुस्तकानि लिखित्वा स्वातन्त्र्य आन्दोलने सक्रिय भूमिकां निर्वहति स्म। चतुर्थः
भगवदाचार्यः ये रामानंद संप्रदायस्य महान् सन्तः स्वामी भगवदाचार्यः वैष्णवाचार्यः आसीत्। काव्यशृङ्खलायाः अपि तेषां काव्यशृङ्खलायाः अपि स्वतन्त्रता आन्दोलने महत्वपूर्ण योगदानम् अस्ति। तेन लिखितं ग्रन्थत्रयं प्रसिद्धम् अस्ति। भारत पारिजातं, पारिजातापहारं, पारिजातसौरभम्। भगवदाचार्यः भारत पारिजातं नामक ग्रन्थे महात्मा गान्धिनः जन्मनः आरभ्य साबरमती से उल्लेखं कृतम्। द्वितीयः ग्रन्थः पारिजातापहारम्। अस्मिन् ग्रन्थे भारत छोड़ो आन्दोलनस्य इतिहासं वर्णितम्। पारिजात सौरभम् इति तृतीयः ग्रन्थः। अस्मिन् ग्रन्थे महात्मा गान्धी महोदयस्य स्वर्गारोहण पर्यन्तम् इतिहासं वर्णितम्। स्वामी भगवदाचार्यस्य सान्निध्ये शताधिक नाथपन्थी संताः, पंडिताः, पुरोहितान् च स्वतन्त्रता आन्दोलने भागं गृहीतवन्तः। द्वारका शारदापीठश्च शङ्कराचार्यः, स्वामी स्वरूपानन्द सरस्वती अपि महात्मा गान्धिना सह अनेक आन्दोलने भागं गृहीतवन्तः। अनेकाः सन्ताः सन्यासिना च आन्दोलने स्वमहत्वपूर्ण भूमिका निर्वहन् कृतवन्तः। अस्मिन् स्वतन्त्रता आन्दोलने संस्कृत साहित्यस्य महत्वपूर्ण योगदानं वर्तते। केचन नाम एव अहं वदामि। पंडिता क्षमारावः, तस्याः ग्रन्थाः सत्याग्रह गीता, उत्तर सत्याग्रह गीता, स्वराज्य विजयः च। अन्य अनेकाः विद्वांसः अपि यथा रवीन्द्रनाथ ठाकुरः, विधुशेखर भट्टाचार्यः, महादेव शास्त्री, गोपाल शास्त्री, नारायण शास्त्री खिस्ते, राव भट्टाचार्यः इत्यादयः कविः लेखकः अपि स्वमहत्वपूर्ण योगदानं स्वतन्त्रता आन्दोलने दत्तवन्तः। प्रसिद्ध संस्कृत ग्रन्थेषु राजभक्ति प्रकाशः, जॉर्ज चरितम् अपि अति प्रसिद्धाः ग्रन्थाः सन्ति। संस्कृत विद्वानानां योगदानस्य महत्त्वम् उपरि अपि अहं किञ्चित् वक्तुम् इच्छामि। तो केचन बिन्दवः सन्ति। प्रथमः संस्कृतेः ज्ञानस्य च संरक्षणम्। भारतीय संस्कृते ज्ञानस्य च संरक्षणे संस्कृत विद्वांसः महत्वपूर्णां भूमिकां निर्वहन्ति। द्वितीयः बिन्दुः स्वतन्त्रता आन्दोलने योगदानं। संस्कृत विद्वांसः स्वातन्त्र्य आन्दोलने सक्रिय भूमिका निर्वहन्ति स्म। देशस्य स्वातन्त्र्ये च योगदानं ददति स्म। तृतीयः बिन्दुः शिक्षा जागरूकता च। संस्कृत विद्वांसः शिक्षायाः जागरूकतायाश्च माध्यमेन स्वातन्त्र्यस्य महत्त्वं जनान् कथयन्ति स्म। भारतीय स्वतन्त्रता आन्दोलने अस्मिन् प्रकारेण भारतीय स्वतन्त्रता आन्दोलने संस्कृत विद्वानानां योगदानं महत्वपूर्णं स्मर्यन्ते। इदानीम् अहं किञ्चित् संस्कृत भाषायाः महत्त्वं विषये अपि वक्तुम् इच्छामि। सम्प्रति अस्माकं देशे नानाविधाः भाषाः प्रचलन्ति स्म, यथा हिंदी, इंग्लिश, उर्दू, अरबी, बंगला आदयः। किन्तु आसाम संस्कृत भाषायाः महत्त्वम् अतीव गौरवशालिनम्
अस्ति। सर्वासां भाषाणां जननी संस्कृता अस्ति। अस्माकं भारतीयानां सम्पूर्णसाहित्यम् अपि यथा वेद रामायण महाभारत पुराण दर्शन धर्मशास्त्र काव्यम नाटकं च संस्कृत भाषायाम् एव निबद्धं वर्तते। संस्कृत भाषायाः महत्त्वं न केवलं भारतीयैरेव अपितु पाश्चात्यैरपि सानन्दम् अङ्गीक्रियते। विश्वस्य प्राचीनतमं साहित्यम् अत्रैव उपलभ्यते। विश्वसंस्कृतेर् आधारशिला संस्कृतवाङ्मये एव प्राप्यते। मैकडॉनल् मतानुसारं समग्र सभ्यतायाः मूलं संस्कृतं वाङ्मये एव निहितम्। संगणकस्य कृते अपि संस्कृतभाषा सर्वाधिक उपयुक्ता भाषा अस्ति। संस्कृत भाषा वैज्ञानिकी भाषा अपि अस्ति। अतएव अस्मिन् स्वतन्त्रे भारते राष्ट्रे संस्कृत अध्ययनस्य महती आवश्यकता अस्ति। संस्कृत भाषा सर्वेषां कृते महत्वपूर्णा अस्ति। अतः मम एतत् उद्बोधनम् अस्ति यत् सर्वे संस्कृतभाषां पठन्तु जानन्तु च। संस्कृतभाषा न कठिना न क्लिष्टा। यथा एकं गीतम् अपि अस्ति, सुरस सुबोधा विश्वमनोज्ञा ललिता हृत्या रमणीया अमृतवाणी संस्कृत भाषा नैव क्लिष्टा न च कठिना नैव क्लिष्टा न च कठिना नैव क्लिष्टा न च कठिना। अतः धन्यवादः। अहम् एतत् जानामि यत् अद्य व्याख्यानेन माध्यमेन छात्राः शिक्षकाः च अवश्यम् एव लाभं स्वीकरिष्यन्ति। धन्यवादः। धन्यवादाः महोदया। सविस्तरेण यथा विषयः अस्ति स्वतन्त्रता आन्दोलने संस्कृतस्य संस्कृतविद्वांसानां च योगदानम्। एतस्मिन् विषये महोदया सविस्तरेण अस्माभिः कृते उक्तवती। अतः महोदयानां बहुशः धन्यवादाः व्यहरामि। भवदीय मार्गदर्शनेन वयं पाथेयरूपेण स्वीकृत्य कार्यं करिष्यामः। पुनः पौर्णेन पुनः धन्यवादाः च। यथा अस्माकं परम्परा अपि अस्ति, वदामः धन्या भारत भूरेशा धन्या अस्माकं परम्परा। यत् अतिथीनां धन्यवादं कर्तुम् अस्माकं प्रशिक्षकः विष्णुपाठक महाभागाः सादरं प्रार्थयन्ते यत् आगतानां प्रतिभागिनां सर्वेषां च धन्यवादं कुर्वन्तु इति विष्णुपाठक महोदया। पूर्वं प्रस्तुति भवेत्, अनन्तरं धन्यवादज्ञापनम्। इदानीं समयः अस्ति। अस्तु। अद्य अस्माकं सौभाग्यं यत् संस्कृतस्य परं विदुषी पास्केभ्यः श्रीमतेभ्यः डॉक्टर निशा खन्ना महोदयाभ्यः सर्वेषां पक्षतः हार्दं धन्यवादं विज्ञापयामि।
उक्तं यथा वर्तते। इतोपि सुरस्य सुबोधा विश्वमनोज्ञा धन्यवादः। तत्रस्य प्रेरणादायकेभ्यः अस्मत्संरक्षकेभ्यः मान्य विज्ञापयामि। संस्थानेन सञ्चालितायाः समग्र सम्भाषण योजनायाः यः पर्यवेक्षकं करोति तस्मै योजना पर्यवेक्षकेभ्यः महोदयेभ्यः हार्दं धन्यवादं विज्ञापयामि। येषां नेतृत्वे सम्पाद्यते तादृश प्रशिक्षण प्रमुखेभ्यः सुधीष्टकुमार महाभागेभ्यः हार्दं धन्यवादं विज्ञापयामि। योजना समन्वयने, कक्षा प्रबन्धने, प्रशिक्षक प्रबन्धने च निरन्तरं निरतेभ्यः प्रशिक्षक समन्वयकेभ्यः श्री धीरज मैठारी, श्री दिव्यरंजना, सुश्री राधा शर्मा इत्येतेभ्यः हार्दं धन्यवादं विज्ञापयामि। सत्र संचालने सहकृतभ्यः मीना कुमारी, माला महोदयेभ्यः हार्दं धन्यवादं विज्ञापयामि। कार्यक्रमे गीतिकां प्रतिभा प्रदर्शनम् इति एतेषु भागग्रहणं ये कृतवन्तः तेभ्यः शिक्षार्थिभ्यः अन्येभ्यः उपस्थितेभ्यः योजनायाः अस्याः प्राणभूतेभ्यः शिक्षार्थिभ्यः अन्य सामाजिकेभ्यः च हार्दं धन्यवादं विज्ञापयामि। पुनः पुण्येन पुनरेकवारं सर्वेभ्यः सादरं धन्यवादाः। धन्यवादाः। भवतः कृते बहुशः धन्यवादाः। धन्यवादाः। यथा भगिनी उक्तवती यत् सा संस्कृतं जानाति, संस्कृतं वदति अपि, किन्तु तस्याः कृते अवसरः न लब्धः कदापि। पश्यन्तु भवन्तः अपि उत्तर प्रदेश संस्कृत संस्थानं तादृशम् अवसरमपि प्रददाति यत् भवन्तः स्वस्य प्रतिभाम् अत्र आगत्य प्रस्तुवन्तु। ऑफलाइन मध्ये यदा कदा समस्या भवति, समयः न भवति, न गन्तुं शक्नुमः कार्यक्रमं प्रति, किन्तु ऑनलाइन मध्ये एतादृशी अपि समस्या नास्ति। वयं यत्र कुत्रापि भवामः आगच्छामः, स्वप्रस्तुतिं प्रस्तुतुं शक्नुमः। अस्तु, धन्यवादाः उत्तर प्रदेश संस्कृत संस्थानस्य अपि। पुनः सर्वेषां प्रतिभागिनां कृते अपि अहं बहुशः धन्यवादं करोमि। इदानीं वयं यथा जानीमः एव, वयं कार्यक्रमस्य आन्तयं प्राप्तवन्तः। कार्यक्रमः सकुशलम् अभवत्। इदानीं यथा वयं जानीमः कस्यचित् कार्यक्रमस्य यदा वयम् अन्त्यं प्रति गच्छामः, अन्ते शान्तिमन्त्रः भवति। अतः अहं शान्तिमन्त्राय सुषमा भगिनीम् आह्वयामि। भगिनी आगच्छन्तु, शान्तिमन्त्रं कुर्वन्तु इति। सुषमा भगिनी। आं महोदय। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखमाप्नुयात्। ॐ शान्ति शान्ति शान्तिः। सर्वेभ्यो नमो नमः। धन्यवादः।